नमो अग्र्याय च प्रथमाय च नम आशवे चाचिराय च नमः शीघ्रियाय च शीघ्राय च नमो ऊर्ध्याय चावस्वल्याय च नमः स्रोतस्याय च दीर्घ्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय चापगल्भाय च नमो जगन्याय च पुत्र्याय च नमः श्रोत्याय च प्रतिसंज्ञाय च नमो याम्याय च क्षेम्याय च नमः पूर्वज्ञाय च कल्याय च नमः श्रोत्याय च अवसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चातुरथाय च नमः सूराय चावविन्दते च नमो पद्मिने च वधूधिने च नमो गिर्गिने च कवचिने च नमः सुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च नन्दाय च नमो दुष्टवे च प्रभुषाय च नमो भूताय च प्रहिताय च नमो निषङ्गिने चेषुषिमते च नमस्तेक्षेषवे च युधिने च नमः स्वायुधाय च सुसंवने च नमः सुष्याय च वत्साय च नमः काठ्याय च नीत्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैसन्ताय च नमः कूप्याय च वक्ष्याय च नमो वंश्याय च वंशाय च नमो वेद्याय च विद्युत्याय च नमः शीघ्रियाय च तप्याय च नमो वात्स्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः साम्राय च रुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो अन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तेत्स्याय च पूर्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आचार्याय चंद्रशेखर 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 पाहि मां चंद्रशेखर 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 रक्ष मां चंद्रशेखर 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 पाहि मां चंद्रशेखर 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 रक्ष माम् रत्नसानुशरासनं रजताद्रिशृङ्गनिकेतनं सिञ्जनीकृतपन्नगेश्वर मच्युतानलसायकं क्षिप्रदग्धपुरत्रयं त्रिदिवालयैरभिवन्दितं चन्द्रशेखरमाशये मम किं करिष्यति वै यमः पञ्चपादपपुष्पगन्धपदाम्बुजद्वयशोभितं फाललोचनजातपावकदग्धमन्मथविग्रहं भस्मदिग्धकळेबरं भवनाशनं भवमव्ययं चन्द्रशेखर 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 रक्ष माम् मत्तवारणमुख्यचर्मकृतोत्तरीयमनोहरं पङ्कजासन पद्मलोचन पूजिताङ्घ्रिसरोवरं देवसिन्धुतरङ्गसीकरसिक्तशुभ्रजटाधरं चन्द्रशेखर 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 पाहि माम् यक्षराजसखं भगाक्षहरं भुजङ्गविभूषणं शैलराजसुतापरिष्कृतचारुवामकळेबरं क्ष्वेलनीलगलं परश्वधधारिणं मृगधारिणं चन्द्रशेखर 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 पाहि माम्
कुण्डलीकृतकुण्डलेश्वरकुण्डलं वृषवाहनं नारदादिमुनीश्वरस्तुत वैभवं भुवनेश्वरम् अन्धकान्तकमाश्रितामरपादपं शमनान्तकं चन्द्रशेखर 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 रक्ष माम्। भेषजं भवरोगिणामखिलापदामपहारिणं दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनं भक्तिमुक्तिफलप्रदं सकलाघसङ्घनिबर्हणं चन्द्रशेखर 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 रक्ष माम्। भक्तवत्सलमर्चितं निधिमक्षयं हरितम्बरं सर्वभूतपतिं परात्परमप्रमेयमनुत्तमं सोमवारणभूहुताशन सोमपानिखिलाकृतिं चन्द्रशेखर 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 पाहि माम्। विश्वसृष्टिविधायिनं पुनरेव पालनतत्परं संहरन्तमपि प्रपञ्चमशेषलोकनिवासिनं क्रीडयन्तमहर्निशं गणनाथयूधसमन्वितं चन्द्रशेखर चन्द्रशेखर